समानार्हता। बहुवारं विफलतां प्राप्य अपि स्वीकृतं कार्यम् अपरित्यजन् त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शवं स्कन्धे आरोप्य यथापूर्वं मौनेन श्मशानाभिमुखं प्रस्थितः। तदा शवान्तर्गतः वेतालः, हे राजन्, एतादृशे घोरे अन्धकारे मध्यरात्रसमये अपि किं साधयितुं भवान् एतादृशं कठिनं परिश्रमं कुर्वन् अस्ति इति अहं न जानामि। राज्ञः सभायां तु मन्त्रिणः, सेनाधिपतयः, पण्डिताः च भवन्ति, किन्तु तेषु केचन कदाचित् स्वार्थसाधनाय अन्येन केनापि कारणेन वा सम्प्रदायविरुद्धायाः समस्यायाः परिहारः सुलभतया प्राप्तव्यः इति कृत्वा एतादृशेषु विचित्रेषु कार्येषु राजानं प्रवर्तयन्ति। भवान् अपि तादृशानां दुष्टानां प्रेरणया एतादृशे कार्ये प्रवृत्तः स्यात् इति मम सन्देहः। यदि तत्र यथार्थता स्यात् तर्हि भवतः जागरणं मया करणीयम् एव। तदर्थं वाहीकनामकस्य मूर्खस्य कथां वदामि, श्रद्धया शृणोतु तावत् इति वदन् कथाम् आरब्धवान्। कदाचित् सुकेशः नाम राजा आसीत्। कलासु अधिका प्रीतिः आसीत् तस्य। तस्य आस्थाने विविधेषु शास्त्रेषु निपुणाः बहवः पण्डिताः आसन्। सुकेशः यत्र कुत्रापि गमनसमये आत्मना सह पण्डितान् अपि नीत्वा विरामसमये तैः सह सम्भाषमाणः आनन्देन कालं यापयति स्म। तस्मिन् राज्ये प्रकृतिसौन्दर्येण प्रसिद्धः चित्रपुरी नामकः कश्चन ग्रामः आसीत्। कदाचित् राजा सुकेशः पण्डितैः परिवारेण च सह तं ग्रामं गत्वा ग्रामात् बहिः कृत्रिमकुटीरान् निर्माय वासं कृतवान्। तस्मिन् ग्रामे वाहीकः नाम कश्चन मूर्खः आसीत्। विश्वे मया अज्ञातः विषयः कोऽपि नास्ति इति सः भावयति स्म। तेन सह वादः व्यर्थः इति मत्वा तस्य ग्रामस्य पण्डिताः तेन उच्यमानं सर्वं श्रुत्वा मौनेन तिष्ठन्ति स्म। तेन वाहीकस्य मनसि अहं सर्वश्रेष्ठः इत्येषः भावः दृढः अभवत्। वाहीकस्य मेनका नाम अनुजा आसीत्। सा साक्षात् देवलोकात् अवतीर्णा अप्सराः इव आसीत्। तस्य ग्रामस्य बहवः युवकाः मेनका परिणेतव्या इति स्वप्नं पश्यन्तः आसन्। ते वाहीकस्य तोषणार्थं तं बहुधा श्लाघन्ते स्म। तेन वाहीकस्य गर्वः इतोपि अधिकः अभवत्। महाराजः पण्डितैः सह आगत्य ग्रामात् बहिः वासं कृतवान् अस्ति इति वाहीकः ज्ञातवान्। अनुक्षणं सः तेषां पण्डितानां समीपं गत्वा, भोः विद्वद्वरेण्याः, मदन्यः महापण्डितः अस्मिन् ग्रामे नास्ति इति अस्य ग्रामस्य पण्डिताः सर्वे अङ्गीकृतवन्तः सन्ति। अस्माकं ग्रामस्य युवकाः तु मां शिरसि ऊढ्वा सर्वत्र नेतुम् अपि सिद्धाः सन्ति। यद्यपि मया जीवने तावत् साधितमस्ति, तथापि मम एका इच्छा अद्यपर्यन्तम् अपूर्णा एव अस्ति। भवादृशैः पण्डितैः सम्मानितः भवेयम् अहम् इत्येव मम इच्छा इति उक्तवान्। ते पण्डिताः एतं वाहीकं महान्तं पण्डितं मत्वा शास्त्रीयान् कांश्चन प्रश्नान् पृष्टवन्तः। तेन दत्तानि उत्तराणि श्रुत्वा ते, एषः परममूर्खः इति ज्ञात्वा, भवान् परममूर्खः, भवतः उपहासार्थमेव सर्वे भवन्तं श्लाघन्ते इति उक्तवन्तः। पण्डितानां वचनं श्रुतवतः वाहीकस्य कोपः आगतः।
सः तान् उक्तवान्, अद्य पर्यन्तं कोऽपि मम परीक्षां न कृतवान्, एवम् अपमाननमपि न कृतवान्। अहं भवतः उद्दिश्य मां सम्मानयन्तु इति उक्तवान्, न तु मम परीक्षां कुर्वन्तु इति। एतादृशान् भवतः सर्वान् महाराजः स्वस्य आस्थाने किमर्थं वा स्थापितवान् अस्ति इति अहं न अवगच्छामि इति। तस्य वचनेन पण्डिताः कुपिताः सन्तः अपि कोपम् अप्रदर्शयन्तः तम् उद्दिश्य, भोः वाहीक, भवतः एतस्य प्रश्नस्य उत्तरं वयं न जानीमः। पार्श्वे विद्यमाने कुटीरे महाराजः एव अस्ति, गत्वा तम् एव पृच्छतु इति उक्तवन्तः। वाहीकः साक्षात् महाराजस्य समीपं गतवान्। महाराजस्य सौन्दर्यं दृष्ट्वा आश्चर्यचकितः वाहीकः महाराजं, प्रभो, भवान् तु मन्मथः इव महासुन्दरः अस्ति। तादृशः भवान् स्वस्य आस्थाने मूर्खान् पण्डितान् किमर्थं स्थापितवान् अस्ति इति पृष्टवान्। तस्य वचनस्य श्रवणेनैव सः परममूर्खः इति ज्ञात्वा महाराजः, मम आस्थानस्य पण्डितेषु भवता का न्यूनता दृष्टा अस्ति, वदतु तावत् इति उक्तवान्। तदा वाहीकः महता उत्साहेन, ते मम सम्माननं निराकृतवन्तः, एतत् एव तेषु विद्यमाना न्यूनता, भवान् तान् किञ्चित् बोधयतु। यदि ते मम सम्माननं न अङ्गीकरिष्यन्ति तर्हि भवान् तान् स्वस्य आस्थानतः प्रेषयतु इति उक्तवान्। यदि अहं भवतः वचनं न अङ्गीकुर्यां तर्हि भवान् किं करिष्यति इति तं प्रचोदयन् पृष्टवान् महाराजः। राज्ञः प्रश्नस्य किम् उत्तरं दातव्यम् इति न ज्ञातवान् वाहीकः। ग्रामस्य युवकाः अपि कदाचित् तादृशेन प्रश्नेन एव तं पीडयन्ति स्म। तदा सः, अहं भवद्भ्यः मम भगिनीं न ददामि इति वदन् तान् भाययति स्म। तदा ते तस्य वचनं शृण्वन्ति स्म। वाहीकः तत् स्मृत्वा महाराजम् उद्दिश्य, अहं भवते मम भगिनीं दत्त्वा विवाहं न करिष्यामि इति उक्तवान्। वाहीकस्य तादृशं वचनं श्रुत्वा महाराजः उदरोपपीडं हसितवान्। एतादृशस्य मूर्खस्य भगिनी अपि महामूर्खा एव स्यात्। तया सह सम्भाषणेन मम इतोपि सन्तोषः भवेत् इति चिन्तयन् महाराजः वाहीकम् उद्दिश्य, एकवारम् अहं भवतः भगिनीं द्रष्टुम् इच्छामि, पश्चात् भवतः सम्माननस्य विषयं चिन्तयिष्यामि, भवतु किम् इति पृष्टवान्। वाहीकः महाराजस्य वचनम् अङ्गीकृत्य तं स्वगृहं नीत्वा तस्मै स्वभगिनीं दर्शितवान्। मेनकायाः सौन्दर्यं दृष्ट्वा महाराजः दिग्भ्रान्तः अभवत्। तया सह किञ्चित् सम्भाषणेनैव महाराजः ज्ञातवान् यत् एषा अग्रजः इव मूर्खा न, अपि तु व्यवहारकुशला, बुद्धिमती च अस्ति इति। अतः महाराजः तां, सुन्दरी, भवती वस्तुतः महाराज्ञी भवितुम् अर्हा, किं भवती मया परिणीता भवितुम् इच्छति इति पृष्टवान्। तदा वाहीकः मध्ये प्रविश्य, महाप्रभो, यदि आस्थानस्य पण्डितानां द्वारा भवान् मम सम्माननं कारयिष्यति तर्हि एव अहम् एषः विवाहः भविष्यति इति अहं पूर्वमेव उक्तवान् अस्मि। तं स्मरति खलु भवान् इति उक्तवान्। तदा महाराजः कोपेन, आवाभ्याम् अङ्गीकृतं विवाहं निराकर्तुं कः अस्ति भवतः अधिकारः? भवान् यावत् धनम् इच्छति तावत् पृच्छतु, ददामि। तेनैव भवता तृप्तेन भवितव्यम्। उन्मत्तवत् यत्किमपि पृच्छति चेत् भवतः शरीरे प्राणाः एव न भवेयुः इति उक्तवान्। तदा मेनका महाराजं शान्तं कुर्वती, देव, एषः मम साक्षात् अग्रजः, अपि च एषः किमपि महत् न पृष्टवान्।
एतस्य इच्छां पूरयितुं भवान् न शक्नोति इत्यपि न। भवतः विवाहं ससन्तोषम् अङ्गीकृतवत्याः मम निमित्तं भवान् एतावदपि कर्तुं न शक्नोति किम् इति पृष्टवती। महाराजः अपि चिन्तितवान् यत् सा युक्तमेव वदन्ती अस्ति इति। अतः सः तत् अङ्गीकृतवान्। अनन्तरं सः स्वस्य कुटीरं गत्वा पण्डितान् सर्वान् आहूय प्रवृत्तं सर्वं तान् निवेद्य, मेनकायाः दर्शनेनैव अहं तस्याम् अनुरक्तः अस्मि। आवयोः विवाहार्थं भवद्भिः सहयोगः दातव्यः इति भवत्सु मम निवेदनम् इति उक्तवान्। महाराजस्य वचनं श्रुत्वा ते परस्परं मुखं दृष्टवन्तः। यदि वाहिकस्य सम्माननं क्रियेत तर्हि निश्चयेन जनाः अन्यथा सम्भाषणं करिष्यन्ति। एकस्याः स्त्रियाः निमित्तं महाराजः मूर्खस्य सम्माननं कारितवान्। पण्डिताः तत् कृतवन्तः इति या वार्ता प्रसृता भविष्यति सा तु अत्यन्तम् अपमानकरी एव इति चिन्तयित्वा सर्वे पण्डिताः स्वस्य अनङ्गीकारं सूचितवन्तः। अपि च यदि अनुरोधः क्रियेत तर्हि आस्थानमेव परित्यज्य गमिष्यामः इति उक्तवन्तः। पण्डितान् किमपि वक्तुम् अशक्तः, मेनकां परित्यक्तुम् अपि अशक्तः महाराजः मनसि क्लेशम् अनुभवन् दिने दिने कृशः सञ्जातः। तं विचारं ज्ञात्वा मेनका तान् सर्वान् पण्डितान् अपि स्वगृहं प्रति निमन्त्रितवती। यदा ते आगताः तदा योग्यरीत्या तेषाम् आतिथ्यं कृत्वा सा तान् उक्तवती, भोः विद्वद्वरेण्याः, भवन्तः तु ज्ञानिनः, राज्ञः समस्यां परिहर्तुं भवन्तः समर्थाः, किन्तु किमर्थम् अस्मिन् विषये भवतां ज्ञानं राज्ञः उपकारं जायमानं नास्ति इति तु मया न ज्ञायते इति। तदा ते पण्डिताः अपि प्रामाणिकतया उक्तवन्तः, भगिनी, भवत्या उक्तं युक्तम् एव। अस्माकं पाण्डित्यं राज्ञः उपकाराय कल्पते स्म अद्यपर्यन्तम् अपि। परम् अधुना कस्यचित् मूर्खस्य अनुजया सह तस्य विवाहकारणविषये वयं क्लेशम् अनुभवन्तः स्मः इति। तस्य कारणं किम् इति पृष्टवती मेनका। यदि विवाहः कारणीयः तर्हि अस्माभिः तस्य मूर्खस्य सम्माननं करणीयं, येन अस्माभिः अपमाननं निन्दनं च सोढव्यं भवेत्। अपि च मूर्खस्य सम्माननकरणं पण्डितस्य न भूषणम् इति उक्तवन्तः। तदा मेनका पृष्टवती, मम अग्रजः सम्माननाय अर्हः इति यदि अहं निरूपयिष्यामि तर्हि भवन्तः तस्य सम्माननं करिष्यन्ति किम् इति। भवत्याः अग्रजस्य तादृशं ज्ञानं किं वा अस्ति? केन आधारेण तं सम्माननार्हं निरूपयति भवती इति आश्चर्येण पृष्टवन्तः ते। तदा मेनका हसन्ती, तत् निरूपयितुं मम अग्रजस्य कापि अर्हता न अपेक्षिता, मम व्यवहारज्ञानमेव तदर्थम् अलम् इति उक्तवती। अनन्तरं सा विविधेभ्यः देशेभ्यः आगतैः युवकैः तस्यै आनीय दत्तानि उपायनानि तेभ्यः पण्डितेभ्यः दर्शितवती। एकस्यां पेटिकायाम् एका निम्बशलाका आसीत्। तां शलाकां काम्बोजदेशात् आगतः कश्चित् युवकः दत्तवान् आसीत्। तस्मिन् देशे श्रीगन्धवृक्षः महता प्रमाणेन उपलभ्यते स्म। अतः पाकं कर्तुं काष्ठरूपेण अपि तस्य एव उपयोगः क्रियते स्म। किन्तु तस्मिन् देशे निम्बवृक्षाः अतिविरलाः आसन्। अतः तत्रत्याः निम्बशलाकाम् अमूल्यां भावयन्ति स्म। तादृशीम् अमूल्यां निम्बशलाकाम् उपायनीकृतवान् आसीत् काम्बोजीयः युवकः। अन्यस्यां पेटिकायाम् एकं ताम्रस्य अङ्गुलीयकम् आसीत्। तस्मिन् देशे स्वर्णखन्यः भूरिशः आसन्। पाकार्थम् अपि
सुवर्णपात्राणि एव उपयुज्यन्ते स्म। तत्र ताम्रम् अधिकं न आसीत् इति कारणेन केवलम् आभरणस्य निर्माणार्थं तस्य उपयोगः क्रियते स्म। ताम्रं शीघ्रं क्षुण्णं भवति स्म इति कारणेन तत्र किञ्चित् मात्रेण सुवर्णं योजयन्ति स्म ते। तथा किञ्चित् सुवर्णं योजयित्वा कृतम् आसीत् तत् अङ्गुलीयकम्। तस्मिन् देशे ताम्रस्य मूल्यं सुवर्णात् अपि अधिकम् आसीत् इति कारणेन तस्य ताम्राङ्गुलीयकस्य मूल्यमपि अधिकम् आसीत्। अतः एव तत् उपायनीकृतवान् आसीत् सः तरुणः। अन्यस्यां पेटिकायाम् एकः अङ्गारखण्डः आसीत्। तं यः दत्तवान् तस्य देशे वज्रं सर्वत्र लभ्यते स्म। अङ्गारः तस्मिन् देशे विरलः आसीत् इति कारणेन तत्र तत् अमूल्यमेव आसीत्। एवं मेनका तादृशानि एव बहूनि वस्तूनि पण्डितेभ्यः दर्शितवती। तानि सर्वाणि दृष्ट्वा आश्चर्येण एतादृश्यः वार्ताः अन्येषां मुखात् पूर्वं श्रुताः आसन्। अद्य भवत्याः समीपे एतादृशानि विलक्षणानि उपायनानि दृष्टवन्तः वयम्। भवती अदृष्टवती एव इति उक्तवन्तः। तदा मेनका उक्तवती, भवन्तः तु पण्डिताः, अतः एतस्य सर्वस्य दर्शनेन मम अग्रजस्य मूल्यं भवन्तः ज्ञातवन्तः इति भावयामि। अतः तस्य सम्माननं कृत्वा महाराजेन सह मम विवाहः यथा भवेत् तथा कुर्वन्तु इति। तदा पण्डिताः, भवत्याः वचनम् एव विचित्रम् अस्ति। एतेषां वस्तूनां दर्शनेन भवत्याः अग्रजः कथं सम्मानार्हः अभवत्? कृपया भवती एव विवृणोतु इति उक्तवन्तः। तदा मेनका हस्तौ बद्ध्वा, पूज्याः, भवन्तः सर्वे पण्डिताः प्राज्ञाः च मां परीक्षितुं भवन्तः एवं पृच्छन्तः सन्ति इति अधुनैव भवन्तः सर्वं ज्ञातवन्तः सन्ति इति च अहं भावयामि इति उक्तवती। तदा पण्डिताः चिन्तनम् आरब्धवन्तः। केषाञ्चित् निमेषाणाम् अनन्तरं कश्चित् वृद्धः पण्डितः उत्थाय मन्दहासेन सह मेनकायाः आशीर्वादं कुर्वन् उक्तवान्, पुत्री, वयं पण्डिताः इति यः अहङ्कारः आसीत् सः भवत्याः वचनैः दूरं गतः। मूर्खस्य सम्माननम् इति विषये यदि अस्माभिः सूक्ष्मतया चिन्तनं कृतं स्यात् तर्हि अस्माकं कारणेन महाराजस्य एतावत्पर्यन्तं मनःक्लेशः न अभविष्यत्। मूर्खस्य सम्माननविषये भवती यथा चिन्तितवती तथा पूर्वं केनापि न चिन्तितम्। बुद्धिमती भवती अस्माकं देशस्य राज्ञी भविष्यति इति तु जनानां भाग्यम् एव इति। तावती काले मेनका आत्मना प्राप्तानां वस्तूनां द्वारा किं वक्तुम् इच्छन्ती अस्ति इति अन्ये पण्डिताः ज्ञातवन्तः आसन्। अतः ते सन्तोषेण करताडनं कृतवन्तः। एवं कथां समाप्य वेतालः, राजन्, मूर्खः अपि सम्मानार्हः इति चिन्तितवतां राज्ञः सुकेशस्य आस्थानपण्डितानां विषये भवान् किं चिन्तयति? खिन्नः राजा कथञ्चित् तोषणीयः इति कृत्वा पण्डितैः वाहीकस्य सम्माननस्य निर्णयः स्वीकृतः इति अहं भावयामि। मूर्खस्य सम्माननेन पाण्डित्यस्य अपमाननं न भवति किम्? उपस्थिता समस्या कथमपि परिहर्तव्या इति उद्देशेन एव त्वरया ते पण्डिताः एतादृशं सम्प्रदायविरुद्धम् असम्बद्धं कार्यं कर्तुं प्रवृत्ताः इति तु स्पष्टं खलु। एतत् सर्वं भवतु नाम मेनका तेषां वस्तूनां प्रदर्शनद्वारा किं वा वक्तुम् इष्टवती? पण्डितेषु भ्रमं जनयितुं मेनका तथा उक्तवती वा? वृद्धपण्डितेन कृतं तस्याः श्लाघनम्, अन्यैः कृतं तस्य अनुमोदनम् इत्यादिकं सर्वं हास्यास्पदम् इति न भासते किम्? मम प्रश्नानाम् उत्तरं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति।
इति उक्तवान्। तदा त्रिविक्रमः उक्तवान्, लोके विरलानि सर्वाणि वस्तूनि अपि मनुष्यस्य मनः आकर्षन्ति। यत् आकर्षं भवति तत् अमूल्यं प्रशंसनीयं च भवति। अत्यन्तम् अमूल्यानि इति मेनकया दर्शितानि वस्तूनि तस्मिन् देशे निरुपयुक्तानि आसन्। तद्वारा मेनका सूचितवती यत् महापण्डिताः यथा तथा परममूर्खाः अपि क्वचित् सम्मानार्हाः भवन्ति इति। एतत् अवगत्य पण्डिताः निर्णीतवन्तः यत् वाहीकस्य सम्माननेन वाहीकः लोके एव मूर्खतमः इति निरूपितं भविष्यति इति। अतः एव मेनका राज्ञी भविष्यति चेत् प्रजाः इतोपि सुखेन भविष्यन्ति इति ते ज्ञातवन्तः। अपि च आपद्धर्मः इति कारणेनापि पण्डिताः सम्प्रदायस्य विरोधं कृत्वा वाहीकस्य सम्माननम् अङ्गीकृतवन्तः इति। एवं वदता राज्ञा मौनभङ्गः कृतः आसीत् इत्यतः वेतालः ततः अदृश्यः भूत्वा पुनरपि वृक्षम् आरूढवान्।